ॐ विघ्नेशं विघ्नशान्त्यर्थं वाणीं वन्दे विभूतये गुरुं गूढार्थबोधाय प्रणमामि निरन्तरं यस्य निःश्वसितं वेद यो वेद्येभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरं सामवेदजलाकीर्णं छन्दःकल्लोनिसङ्कुलं दत्तग्रहणविदं वन्दे सामवेदमहार्णवम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमिड्यं भवरोगवैद्यं श्रीमद्गुरु नित्यमहं नमामि। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो श्रीनमो गुरुभ्यः श्रीनमो गुरुभ्यः श्रीनमो गुरुभ्यः। ॐ नमः सामवेदाय हरिः ॐ नीलोत्पलदलाभासः सामवेदो हयाननः अक्षमालान्वितो दक्षे वामे कम्बुधरस्मृतः सामप्रियं सामगेयं सामवेदसमन्वितं वामदेवमहं वन्दे सामगाश्च महीसुरान्। ॐ नमः सामवेदाय। ॐ श्रीगुरुभ्यो नमः हरिः ॐ। ॐ अग्न आयाहि वीतये गृढानो हव्यदातये निहोता सत्सि बर्हिषि त्वमग्ने यज्ञानां होता विश्वेशां हितः देवेभिर्मानुषेजने अग्निं दूतं रुणीमहे होतारं विश्ववेदसम् अस्य यत्नस्य सुक्रतुम् अग्निवृत्राणि जङ्घनद्रविडशुर्विपन्यया समिद्धः शुक्र आहुतः प्रेष्ठं वो अतिथिं स्तुषे मित्रमिव प्रियम् अग्नेरथं नवेद्यं त्वन्नो अग्ने महोभिः पाहि विश्वस्या अरातिः उतद्विषोमर्त्यस्य एषुशुब्रवाणिते ग्न इत्थेतरः गिरः एभिर्वर्धा स इन्दुभिः आते वत्सो मनोयमत्परमाचित् सधस्थात् अग्ने त्वां कामये गिरा त्वामग्ने पुष्करादध्यथर्वा निरमन्थत मूर्ध्नो विश्वस्य भागतः अग्ने विवस्वदा भरास्मभ्यमूत एमहे देवो ह्यसिनो दृशे। ॐ नमस्ते अग्नहोजसे गृह्णन्ति देवकृष्टयः अमैरमित्रमर्दय दूतं वा विश्ववेदसं हव्यवाहममर्त्यं यजिष्ठमृञ्जसे गिरा उपत्वा जामयोगिरो देति सतिर्हविष्कृतः वायोरनीके अस्थिरन्न उपत्वाग्ने दिवे दिवे दोषावस्तरधिया भयं नमो भरन्त हेमसि जराबोध तद्विविद्धि विषे विषे यज्ञाय स्तोमं रुद्राय दृशीकं प्रतीत्यं चारुमध्वरं गोपीठाय प्रहूयसे मरुद्भिरग्न आगहि अस्वन्नत्वा वारवन्तं मन्दध्या अग्निनमोभिः सम्भ्राजन्तमध्वराणाम् औरभृगुवच्छुचेमप्नवानवदाहुवे अग्निं समुद्रवाससम् अग्निमिन्धानो मनसाधियं सचेतमर्त्यः अग्निमिन्धे विभस्वभिः आदिप्रत्नस्य रेतसो ज्योतिः पश्यन्ति वासरं परो यदिध्यते दिवि। ॐ अग्निं ववृधन्तमध्वराणां पुरुतमम् अच्छानप्रे सहस्वते अग्निस्तिग्मेन शोचिसायं सद्विश्वन्यात्रिडम् अग्निर्नो वंशते रहिम् अग्ने मृडमहां अस्य य आदेवयुञ्जनं ये तबर्हिरासदम् अग्निरक्षाढो अङ्घसप्रतिस्मदेवरीशतः तपिष्ठैरजरुदः अग्ने युङ्क्षाहि ये तवाश्वासो देवसाधवः अरुं वहन्त्याशवः नीत्वा नक्षविस्पते द्युमन्तं धीमहि वयं सुवीरमग्न आहूत अग्निर्मूधा दिवः ककुत्पतिः पृथिव्या अयम् अपाङ्रेतांसि जिन्वति इममूषु त्वमस्माकं सनिं गायत्रं नव्यांसम् अग्ने देवेषु प्रवोचः तन्त्वा गोपवनो गिराजनिष्ठदग्ने अङ्गिरः सपावकश्रुधिहवं परिवाजपतिः कविरग्निर्हव्यानक्रमीत
दधद्रत्नानि दासुषे उदुत्यं जातवेदसं देवं वहन्ति केतवः वृषे विश्वाय सूर्यं कविमग्निमुपस्तुहि सत्यधर्माणमध्वरे देवममीव चातनं शन्नो देवीरभिष्टये शन्नो भवन्तु पीतये संयोरभिस्रवन्तु नः कस्य नूनं परीडसीधियो जिन्वसि सत्पति गोसाता यस्य ते गिरः ॐ यज्ञायज्ञाव अग्नहे गिरा गिरा च दक्षसे प्रप्रवयममृतं जातवेदसं प्रियं मित्रं न संशिसं पाहि नो अग्नयेकया पाह्यूतद्वितीयया पाहि गीर्भिस्त्रिसृभिरूर्जा